अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। विश्वेश्वरं साम्यमूर्तिं गणपतिगिराङ्गुलं एकां सुशीतां कुर्वे तर्कसङ्ग्रहः। द्रव्यविभागः अस्माभिः दृष्टव्यः। द्रव्यविभागानन्तरं द्रव्यस्य लक्षणं किमिति वक्तुम् आरभते ग्रन्थकारः। द्रव्यत्वजातिमत्वं गुणवत्वं वा द्रव्यसामान्यलक्षणम्। प्रथमं यत् पश्यामः वयं द्रव्यत्वजातिमत्वं द्रव्यसामान्यलक्षणं। लक्षणम् इत्युक्ते किं भवति? लक्षणस्य प्रयोजनः किं भवति इत्युक्ते लक्षणस्य प्रयोगं लक्ष्यम् अन्येभ्यः व्यावृत्तं करोति। यदि अस्माकं लक्ष्यं द्रव्यं पृथिवी इति चिन्तयामः, पृथिवीम् अन्येभ्यः तत् व्यावर्तनं करोति। यदि जलं चिन्तयामः, जलम् अन्येभ्यः व्यावृत्तं करोति। व्यावृत्तम् इत्युक्ते पृथक् करोति। यद् अस्माकं लक्ष्यं वर्तते तत् अन्येभ्यः पृथक् करोति, तदेव लक्षणं भवति। तत्र व्यवहारार्थमपि उपयुज्यते। एतदेव लक्षणस्य प्रयोजनं भवति। अलक्ष्यात् भिन्नं मदाश्रयः इत्यपि वर्तते। अतः यदि अलक्ष्यात् भिन्नम् इत्युक्ते लक्ष्यमेव भवति खलु, तत् मदाश्रयः लक्ष्याश्रयः भवति इति द्योतयति। द्रव्यत्वजातिमत्वम् इत्युक्ते समवायेन द्रव्ये जातिः वर्तते इति। समवायेन द्रव्यत्वजातिमत्वं द्रव्यसामान्यलक्षणम् इति अर्थः तत्र भवति। अतः द्रव्यत्वजातिमत्वं समवायेन तदेव खलु अस्माभिः लक्षणं स्वीकर्तुं शक्यते। एवं स्थिते सति गुणवत्वम् इति द्वितीयदलस्य आवश्यकता तत्र किं वर्तते इति एकः प्रश्नः वर्तते। तदा द्रव्यं द्रव्येतरभेदं द्रव्यत्वात् सिद्ध्यति साधयति इति अनुमानप्रयोगं वर्तते इति चेत् तदा द्रव्यत्वे द्रव्यत्वे द्रव्यं लक्ष्यं भवति। द्रव्यत्वे भवति। लक्षितावच्छेदकं लक्ष्यता द्रव्ये भवति। लक्षितावच्छेदकं द्रव्यत्वे भवति। अस्माकं लक्ष्यं द्रव्यत्वे साध्यव्याप्यहेतुः वक्तव्यं भवति। साध्यं किम्? इतरभेदः, द्रव्येतरभेदः। तस्य द्रव्यत्वात् इति द्रव्यत्वस्य याप्ये तत्र साध्य द्रव्यव्यापक इतरभेदसामानाधिकरण्यं वक्तव्यं भवति तत्र। अतः किं भवति? यदि वदामः चेत् तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगी साध्यसमानाधिकरण्यं व्यापकसमानाधिकरण्यं व्याप्तिः इति वर्तते खलु। इत्युक्ते अत्र परामर्शः किं भवति? परामर्शः भवति अस्माकम् अत्र द्रव्यं द्रव्यत्वाधिकरण अत्यन्ताभाव प्रतियोगी इति इतरभावे समानाधिकरणं इतरभेदे समानाधिकरणं दर्शयति। एवं परामर्शः किं भवति? द्रव्यत्वाधिकरणवृत्ति अत्यन्ताभाव प्रतियोगी इतरभेदसामानाधिकरण्यं द्रव्यत्ववत् इति। अत्र किं भवति? इतरभेदे समानाधिकरण्यं यदि द्रव्यत्वे भासते खलु, इतरभेदे समानाधिकरण्यं द्रव्यत्वे भासते। यदि भासते चेत् तुल्यवृत्तिवेद्यतया किं भवति? तदा द्रव्यत्वे भासते चेत् तुल्यवृत्तिवेद्यतया द्रव्यवृत्तिसामानाधिकरण्यम् इतरभेदेति गृहीतुमेव। यदि इतरभिन्नम् अस्माकं द्रव्यत्वे इतरभिन्नस्य समानाधिकरण्यं द्रव्यत्वे भासते चेत् द्रव्यत्वे अपि इतरभेदस्य सामानाधिकरण्यं वर्तते एव खलु। अतः अनुमितेः पूर्वमेव अत्र द्रव्यसामानाधिकरण्यं तत्र वर्तते, सिद्धः एव। यदि सिद्धः चेत् पुनः तत्र समानाधिकरण्यं साध्यते चेत् तत्र सिद्धसाधनदोषः इति भवति। तदाशङ्कया किं कर्तव्यते? द्रव्यत्वादिति कारणं यदा अन्यकारणमेव तत्र वक्तव्यं भवति खलु। अतः द्रव्यत्वात् आशङ्क्या एव द्रव्यत्वात् इति
तत्र त्यक्त्वा गुणवत्वं वा गुणवत्वं स्वीकर्तुं शक्यते इत्येव। तदा च पक्षतावच्छेदकं द्रव्यत्वं हेतुः अपि द्रव्यत्वम् इत्युच्यते चेत् सिद्धसाधनदोषः। अतः पक्षतावच्छेदकं द्रव्यत्वम् अत्र गुणवत्वम् इति यदा स्वीक्रियते चेत् तत्र हेतुः गुणवत्वमेव भवति। अतः सिद्धसाधनदोषः तत्र न वर्तते इति तत्र उच्यते। लक्षणानि अनेकानि एकस्यैव भवितुम् अर्हन्ति। तत्र नियामकः किम्? अनेकानि लिष्टानि सन्ति चेत् इत्युक्ते तत्र नियामकः असाधारणधर्ममेव लक्षणं भवति। तदेव लक्षणस्य नियामकः भवति। लक्षणानि सर्वेपि किं भवन्ति? स्वलक्षणे समानेतान्येव भवन्ति। लक्षणानां लक्षणं किं भवति? लक्षितावच्छेदकसमनेतत्वं। लक्षितावच्छेदकसमनेतत्वमेव लक्षणानां लक्षणं भवति। तदुक्ते अत्र किं भवति? द्रव्यत्वसमनेतत्वं द्रव्यलक्षणानां लक्षणं भवति। तस्य लक्षितावच्छेदकः द्रव्येतरभेदसाधकः भवेत्। द्रव्येतरभेदसाधकत्वमेव लक्षितावच्छेदकः। द्रव्येतरभेदसाधकानां सर्वेषां लक्षणं द्रव्यसमनेतत्वमेव भवति। तदा यस्मिन् पदार्थे द्रव्यसमनेतत्वं सः द्रव्येतरभेदसाधकः भवति, अन्यः न भवितुम् अर्हति। यत्र यत्र द्रव्यत्वम् इति वदामः वयं, तत्र द्रव्येतरभेदः इत्युक्ते द्रव्यत्वाभाववत् अवृत्तित्वं साध्यते। तद्वर्तते। इतरभेदसाधकानां द्रव्यत्वसमनेतत्वलक्षणम् इतरभेदकसाधकम् इत्युक्ते इतरभेदे अतिव्याप्तिः भवति खलु। तद्वारणाय एव द्रव्यसमनेतत्वे सति इतरभेदभिन्नत्वम् इति वक्तव्यं। द्रव्यसमनेतत्वे सति इतरभेदभिन्नत्वम् इति वक्तव्यं। तदा समवायसम्बन्धेन द्रव्यत्वजातीयत्वं वर्तते इति अस्माभिः दृष्टं। यतः समवायेन प्रति यद्यत् कार्यं भवति तत्र तादात्म्यसम्बन्धेन द्रव्यमेव कारणं भवति इति नियमः। अतः समवायसम्बन्धेन द्रव्यत्वजातीयत्वं वर्तते इति। यदा वयं वदामः चेत् यदि पृथिवी अप् एतानि सर्वाणि तु स्वीकर्तुं न शक्यते। यथा ते सर्वत्र वर्तते इति न वक्तुं शक्यते। द्रव्येषु सर्वत्र वर्तते। ये द्रव्येषु सर्वत्र वर्तते ते अत्र स्वीकर्तुं शक्यते। यदा संयोगसमवायिकारणता किञ्चित् धर्मावच्छिन्ना कारणतात्वात्, विभागसमवायिकारणता किञ्चित् धर्मावच्छिन्ना कारणतात्वात्, आकाशसमवेता समवेतत्वे किञ्चित् धर्मावच्छिन्ना कारणतात्वात् इति एवं वक्तुं शक्यते एव। तदा पृथिव्या तदा साध्यान्तर्गतः किञ्चित् धर्मः जातित्वेन सर्वदा साधयति इति भवति। तदा गुणत्वव्यापकसत्ता भिन्नजातिर्वा गुणवत्वं वा एतदपि समवायेनैव भवति। समवायेन न वदामः चेत् कालिकसम्बन्धेन तत्र अतिव्याप्तिः भवितुम् अर्हति। अतः समवायेन गुणवत्वम् इत्येव स्वीकर्तुम् अर्हति। अत्रापि व्यापकगुणवत्वं स्वीक्रियते। तदा द्रव्यम् इतरभिन्नं द्रव्यत्वात् इति अस्माकं वर्तते चेत् द्रव्यत्वे साध्यव्याप्यहेतुः वर्तते खलु। सिद्धसाधनदोषस्य परिहारार्थम् अस्माकं गुणवत्वं स्वीक्रियते एव। भवतु उत्पन्नं द्रव्यं क्षणं निर्गुणं निष्क्रियं तिष्ठति इति वर्तते खलु। उत्पन्नद्रव्ये अन्यदा उत्पन्नविनष्टघटे उत्पन्नविनष्टघटे गुणः न वर्तते खलु। गुणवत्वं द्रव्यस्य सामान्यलक्षणम् इति वक्तुं कथं शक्यते इति चेत् न। एतत्तु अग्रे आगच्छति, तत्र पश्यामः। यदा लक्षणम् इत्युक्ते दूषणत्रयरहितमेव लक्षणं भवितुम् अर्हति इति तत्र दूषणत्रयम् इत्युक्ते किं किम् इत्युक्ते इदानीम् उच्यते ग्रन्थकारः। लक्षैकदेश अवृत्तित्वम् अव्याप्तिः इति। लक्षैकदेश अवृत्तित्वं लक्ष्यम् अस्माकं स्वीकृतं किं भवति तस्य एकदेशे एव वृत्तित्वं, सर्वत्र न वृत्तित्वं, तदेव अव्याप्तिः भवति। उदाहरणार्थं यदा गोः कपिलत्वम्, अत्र गोसमुदायः वर्तते।
गोः यदि कपिलत्वम् इति लक्षणं वदामः सम्यक् भवति वा इत्युक्ते न भवति। यतः गवि कपिलत्वम् इत्येव नास्ति, गवि शुक्लत्वमपि वर्तते, कृष्णत्वमपि वर्तते। शुक्लगावः अपि गावः एव, कृष्णगावः अपि गावः एव, तेपि गोसमुदाये एव वर्तते, तेपि गावः एव। अतः कपिलत्वमेव गोलक्षणम् इति वक्तुं न शक्यते। कपिलत्वं सर्वत्र न वर्तते, एकदेशे एव वर्तते इति कारणात्, अत्र सर्वं न वर्तते इति कारणात् कपिलत्वं तत्र अव्याप्तिः भवति। अतः गोः कपिलत्वम् इति लक्षणं कर्तुं न शक्नुमः। अलक्ष्य तत्तु प्रथमदोषः। अव्याप्तिः इत्युक्ते एकदेशे लक्ष्ये एकदेशे वर्तनम्, अन्यत्र न वर्तनं, लक्ष्ये एव सर्वत्र न वर्तते इति चेत् अव्याप्तिः भवति। यदा गोः कपिलत्वम्, अलक्ष्यवृत्तित्वम् अतिव्याप्तिः इत्येति वर्तते। यदा अलक्ष्यवृत्तित्वं लक्ष्ये वर्तते एव, लक्ष्ये वर्तते किन्तु अलक्ष्ये अपि वर्तते इति चेत् तत्र अतिव्याप्तिः। अस्माकं लक्षणं गौः। यदि गौः शृङ्गित्वं, यदा गोः शृङ्गित्वम् इति उदाहरणं स्वीकुर्मः, लक्षणं कुर्मः, गोः शृङ्गित्वं लक्षणम् इति वदामः चेत् किं भवति? शृङ्गित्वं गोषु वर्तते एव, सर्वेषु गोषु वर्तते एव, किन्तु गोषु एव वर्तते वा? असाधारणधर्मं खलु लक्षणस्वरूपेण स्वीकरणीयं। यदि तत् अन्यत्र वर्तते चेत् साधारणधर्मः भवेत्। गोः एव, गवि एव किं वर्तते तदेव असाधारणधर्मः भवितुम् अर्हति। यदि शृङ्गित्वम् इति पश्यामः, शृङ्गित्वम् अजेषु वर्तते, हिरणेषु वर्तते, महिषेषु वर्तते शृङ्गित्वं, सर्वत्र पशुषु अपि वर्तते एव। अतः एतत्तु अतिव्याप्तिः। गोः शृङ्गित्वम् अन्यत्र सर्वत्रापि अतिव्याप्तिः भवति कारणात् गोः शृङ्गित्वम् इति लक्षणमपि स्वीकर्तुं न शक्यते। तदेव लक्ष्यमात्र अवर्तनम् असम्भवः। अस्माकं लक्षणं यदि गोः स्वीक्रियते, यदि लक्षणं वदामः, यदा गोः एकसफवत्वम् इति लक्षणं कुर्मः, गोः एकसफवत्वम् इति लक्षणं यदा कुर्मः चेत् किं भवति? गोः एकसफवत्वं नास्ति, अत्र गोः द्विसफवत्वमेव वर्तते। एकसफवत्वं केवलम् अश्वेषु एव वर्तते। गोः सर्वदा सफवत्वम् इत्युक्ते खुरः इति वर्तते खलु, अत्र तत्तु विभक्तः, द्विधा विभक्तः एव भवति। यदि कस्मिंश्चिदपि गवि, अस्माकं लक्ष्ये कस्मिंश्चिदपि गवि एकसफवत्वं कदापि न वर्तते इति चेत् तत् गवि असम्भवदोषग्रस्तः भवति। अतः यदा गोः एकसफवत्वम् इत्यपि वक्तुं न शक्यते। अतः एतद्दूषणत्रयरहितधर्मः लक्षणं, दूषणत्रयरहितः लक्षणधर्मम् एव असाधारणधर्मः इत्युच्यते। असाधारणधर्मः तदेव दूषणत्रयरहितः इत्युक्ते अव्याप्तिदोषः अपि न स्यात्, अतिव्याप्तिदोषः अपि न स्यात्, असम्भवदोषः अपि न स्यात्। एतद्दूषणत्रयरहितः धर्मः असाधारणधर्मः इत्युच्यते। लक्ष्यतावच्छेदकसमनेतत्वधर्मः। लक्ष्यतावच्छेदकसमनेतधर्मत्वम् इत्युक्ते तदा किं भवति? लक्ष्य गौः, लक्षित गड्, लक्षितावच्छेदक गोत्वं, तत्र समनेतत्वधर्म सर्वत्र वर्तते चेदेव लक्षितावच्छेदक समनेतधर्मत्वमेव असाधारणधर्मत्वम् इति उच्यते। तत्र समनेतत्वं नाम, इदानीम् एकम् उदाहरणं वदामि। गोः शास्नादिमत्वं। यदि गवि वयं पश्यामः, यदि गलस्य अधः चर्मः वर्तते खलु, तदेव शास्नादिमत्वं। तत् शास्नादिमत्वं तु गां विहाय अन्यत्र कुत्रापि न भवति। सर्वेषु पशुषु तत्र शास्नादिमत्वं नास्ति, केवलं गोसमूहः एव, गवि एव वर्तते। अतः तदेव तस्य असाधारणधर्मः इत्युच्यते। अतः गोः शास्नादिमत्वम् इत्येव लक्ष्यम् अस्माभिः कर्तव्यम् इति। तदा लक्ष्यतावच्छेदकसमनेतत्वम् असाधारणत्वम्, अनन्तरं व्यावर्तकस्यैव लक्षणत्वे व्यावृतौ अभिधेयत्वादौ च अतिव्याप्तिवारणाय तद्भिन्नत्वं धर्मविशेषणं देयम्
इत्युक्ते यदि व्यावर्तकस्यैव लक्षणते व्यावृत्तिः लक्षणस्य उपयोगः प्रयोजनं किमिति उक्तं व्यावृत्तिः एकः व्यवहारः एकः इति उक्तं खलु यदि व्यावर्तकस्यैव लक्षणं यदि कुर्मः तदा व्यावृत्तौ एतद् लक्षणं तु अतिव्याप्तिः भवति खलु इति तदेव अभिधेयत्वं प्रमेयत्वम् इत्यादि केवलान्वयः वर्तन्ते खलु अभिधेयत्वं सर्वत्र वर्तते यत्र यत्र अभिधेयत्वं तत्र तत्र गौः इति वक्तुं शक्यते वा इति चेत् न शक्यते गां विहाय सर्वत्र अभिधेयत्वं वर्तते महेश्यादिषु अपि वर्तते मनुष्येषु अपि वर्तते घटादिषु अपि वर्तते अभिधेयत्वं जगति सर्वत्र वर्तते केवलान्विनः सर्वत्र वर्तते तत्र किन्तु यत्र यत्र गोत्वं तत्र अभिधेयत्वम् इति वक्तुं शक्यते अतः तत्र अतिव्याप्तिवारणाय तद्भिन्नत्वं धर्मविशेषणं ते तद्भिन्नत्वम् इत्युक्ते तत्र लक्षणे यदा अस्माकं लक्षणं कृतं खलु तत्र तद्भिन्नत्वम् इत्युक्ते व्यावृत्तिभिन्नत्वे सति इति तत्र विशेषणं देयं तदैव अभिधेयत्वभिन्नत्वे सति प्रमेयत्वभिन्नत्वे सति इत्येवं निवेशनं करणीयम् अस्ति व्यवहारस्यापि लक्षणप्रयोजनत्वे भवेत् यदि व्यवहारस्य लक्षणप्रयोजनत्वम् इति उच्यते चेत् व्यवहारः इत्युक्ते द्वितीयः प्रयोजनः खलु यदि व्यवहारः तदा तत्र तु एतद् विशेषं तद्भिन्नत्वे सति तद्भिन्नत्वे सति इति वक्तुं न आवश्यकं व्यवहारसाधारणलक्षणसाधनं यदा गवादिव्यवहारसाधनं व्यावर्तकं सास्मादिमत्वं तदा गवादि इतरभेदोऽपि व्यवहारसाधनः भवति गोत्वं प्रमेयत्वम् अभिधेयत्वम् इति सर्वेषु लक्षणं व्यावृत्तिः लक्षणावच्छेदकम् एतत् सर्वमपि लक्षणं भवितुम् अर्हति लक्ष्यमेव भवेत् यत्र लक्षणं कुर्मः तल्लक्ष्यमेव भवेत् अत्र अतिव्याप्तिः कल्पनीयं न भवति तदैव तत्र निवेशनमपि न कल्पनीयं भवति यतः तत्तु निष्फलः एव भवति व्यवहारत्वे तु तद्भिन्नत्वं कदापि न देयं भवति आवश्यकं नास्ति इति कारणात् न गुणवत्वं न द्रव्यलक्षणं गुणवत्वं द्रव्यलक्षणम् इति उक्तं खलु समवायेन गुणवत्वं द्रव्यलक्षणम् इत्युक्तं समवायेन अवश्यं वक्तव्यम् इति अस्माभिः चिन्तनीयम् अन्यथा कालिकसम्पर्केण तत्र अतिव्याप्तिः स्यात् उत्पन्न आदिक्षण उत्पन्नविनष्टघटे च अव्याप्तिः खलु इति तेषां वादः यदि घटोत्पत्तिसमये घटस्य प्रागभावः वर्तते खलु प्रागभावः वर्तते चेत् तत्र द्रव्यं किमपि नास्ति गुणः कुत्र आश्रयन्ते द्रव्येषु गुणः द्रव्यस्य एव खलु द्रव्येषु एव आश्रयन्ते यद् द्रव्यमेव नास्ति तत्र गुणः कथम् अतः यदा घटम् उत्पद्यते प्रथमम् एकक्षणं तु निर्गुणं निष्क्रियं च तिष्ठति तदेव नियमः सर्वत्र नियमः तत्र तदा सति तदा उत्पन्नघटे एकक्षणपर्यन्तं तत्र गुणवत्वं नास्ति खलु तदैव उत्पन्नविनष्टघटे अपि तत्र गुणवत्वं न वर्तते खलु अतः लक्षणं सम्यक् नास्ति खलु इत्युक्ते तदा नास्ति द्रव्यं यदा उत्पद्यते अग्रिमक्षणे गुणाः तत्र वर्तन्ते एव गुणम् आश्रयते एव द्रव्यम् आश्रयन्ति एव गुणाः अतः तत्र किं वर्तते किं वदामः गुणसमानाधिकरण सत्ताभिन्नजातिमत्वस्य विवक्षितत्वात् अत्र वयं वदामः गुणसमानाधिकरण सत्ताभिन्नद्रव्यत्वव्याप्यजातिमत्वम् इति वदामः चेत् तत्र एवं न भवति यतः सत्ताभिन्नः इति किमर्थं देयम् इत्युक्ते सत्ताभिन्नत्वं सत्ताजातिः द्रव्येषु वर्तते गुणेषु वर्तते कर्मणि च वर्तते त्रिषु वर्तते अतः तादृशजातिः अस्माभिः न स्वीकरणीया केवलं द्रव्यत्वजातिरेव स्वीकरणीयम् इति कारणात् सत्ताभिन्नजाति अन्यथा सत्तायां तत्र अतिव्याप्तिः स्यात् इति कारणात् वयं किं कुर्मः तत्र सत्ताभिन्न इति पदं निवेशनं कुर्मः तदेव द्रव्यत्वव्याप्यजातिमत्वम् इत्यपि वयं कुर्मः तत्र किं भवति उत्पन्नं द्रव्यं समवायेन गुणवत्वं द्रव्यं समवायपदं न वदामः कालिकसम्बन्धेन तत्र अतिव्याप्तिः स्यात् पृथ्वीत्वादिव्याहरणाय तत्र व्यापकत्वनिवेशः स्यात् सिद्धसाधनम् एवं अत्र
अन्यत् किञ्चिदपि अतिव्याप्तिः भवति वा इत्युक्ते इदानीं तु नास्ति, एवं नास्ति। गुणसमानाधिकरण सत्ताभिन्न जातिमत्वस्यैव विवक्षितत्वात् ननु एवमपि एकं रूपं रसात् पृथक् इति व्यवहारात् रूपादौ अतिव्याप्तिः इति चेत् तदा वयं वदामः एकं रूपं रसात् पृथक् इति व्यवहारः अस्माकं लभ्यते एव। इति व्यवहारात् रूपादौ अतिव्याप्तिः भवति खलु एकं रूपम् इत्युक्ते इति चेत् न एकार्धसमवायात् एव। एकार्धम् इत्युक्ते एकस्मिन् अर्थे, एकस्मिन् अर्थे इत्युक्ते एकस्मिन्नेव अधिकरणे समवायात् यदा समवायसम्बन्धेन तादृशव्यवहारः तादृश एकं रूपम् इति एक एव रूपेण स्वीक्रियते, एकं रूपम् इति स्वीक्रियते। अतः तत्र न स्यात् अतिव्याप्तिः। एकार्धसमवायादेव तादृशव्यवहार उपपत्तौ एवं तत्र अतिव्याप्तिः न स्यात्। यतः गुणे गुण अनङ्गीकारात् गुणेषु गुणः कदापि न भवति। अतः एकस्मिन् गुणे एव गुणत्व तत्र वक्तुं न शक्यते। गुणवत्तं सामान्यलक्षणम्। अतः आद्यक्ष्यं तत्र किं वक्ते एकत्वपृथक्त्वादि गुणसमानाधिकरणसत्ताभिन्न गुणत्वजातिमत्यस्य रूपे तदा तत्रापि गुणवत्तं वर्तते अत्रापि गुणवत्तं वर्तते इति वदामः चेत् गुणेषु गुणः कदापि न भवति। गुणस्य अङ्गीकारः न स्यात्। गुणाः द्रव्ये एव भवन्ति इति कारणात् तत्र अतिव्याप्तिः तदा सूचिता भवति। किन्तु एकस्मिन् अर्थे समवायेन यदा द्वयोः एकत्वरूपयोः सत्त्वेन एकं रूपम् इति व्यवहारः भवति, अतः तत्र न अतिव्याप्तिः स्वीक्रियते इति उक्तं। धन्यवादाः, नमस्काराः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।